श्री शिव सहस्त्रनाम स्तोत्र सूतवाच श्रूयताम्भो ऋषिश्रेष्ठा येन तुष्टो महेश्वर तद्यहं कथयाम्यद्य शैवं नाम सहस्त्रकं श्रीविष्णुवाचो। शिवो हरो मृडो रुद्रः पुष्करः पुष्पलोचनः अर्थिगम्यः सदाचारः सर्वः शम्भुर्महेश्वरो चन्द्रपीडश्चन्द्रमौलिर्विश्वं विश्वम्भरेश्वरः वेदान्तसारसन्दोहः कपाली नीललोहितः ध्यानाधारो परिच्छेद्यो गौरी भर्ता गणेश्वरः अष्टमूर्तिर्विश्वमूर्ति त्रिवर्गस्वर्गसाधनः ज्ञानगम्यो दृढप्रज्ञो देवदेव त्रिलोचनः वामदेवो महादेवः पटुः परिगुणो दृढः विश्वरूपो विरूपाक्षो वागीशः शुचिसत्तमः सरप्रमाणसंवादी वृखाङ्को वृषवाहिनः ईशा पिनाकी खट्वांगी चित्रवेशश्चिरन्तनो तमोहरो महायोगी गोप्ता ब्रह्मा चतुर्जटिः कालकालः कृतिवासः सुभगः प्रणवात्मकः उन्नद्रा पुरुषो जुख्यो दुर्वासा पुरुषासनः दिव्यायुधः स्कन्दगुरुः परमेष्ठी परात्परः अनादिमध्यनिधिनो गिरीशो गिरिजाधवः कुबेरबन्धुः श्रीकण्ठो लोकवर्णोत्तमो मृदुः समाधिवेद्यः कोडन्दी नीलकण्ठः परस्वधी विशालाक्षो मृगव्याधः सुरेशः सूर्यतापनः धर्मधाम क्षमाक्षेत्रं भगवान् भगनेत्रवतो उग्रः पशुपतिस्तार्क्ष्यः प्रियभक्तः परन्तपः दाता दयाकरो दक्षा कपर्दी काम शासनः श्मशाननिलयः सूक्ष्मः श्मशानस्थो महेश्वरः लोककर्ता मृगपतिर्महाकर्ता महौषधिः पुत्रो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः नीतिः सुनीतिः शुद्धात्मा सोमः सोमरतः सुखी सोमपोऽमृतपः सौम्यो महातेजा महादितिः तेजोमयो अमृतमयो अन्नमयश्च सुधापतिः अजातशत्रुरालोकः सम्भाव्यो भव्यवाहिनः लोककरो वेदकरः सूत्रकारः सनातनः महर्षि कपिलाचार्यो विश्वदीप्तत्रिलोचनः पिनाकपाणिर्भूर्देवः स्वस्तिदा स्वस्तिकसिद्धिः धातृधामाधामकरः सर्वगः सर्वगोचरः ब्रह्मसर्गविश्वसर्गः कर्णिकारप्रियः कवि शाखो विशाखो गोशाखा शिवो विकगवनुत्तमः गंगाप्लवोदिको भव्यः पुष्करास्तपतिः स्त्रा विजितात्मा विधेयात्मा भूतवाहनसारथि सगणो गणकायश्च सुकीर्तिश्चिन्न संशयः कामदेवः कामपालो भस्मोद्धूलितविग्रहः भस्मप्रियो भस्मसायी कामी कान्तः कृतागमः समावर्तो निवृत्तात्मा धर्मपुञ्जः सदाशिवः अकल्मश्चतुर्बाहुः दुराभासो दुराशिदः दुर्लभो दुर्गमो दुर्गः सर्वायुधविशारदः अध्यात्मयोगनिलयः सुतन्तस्तन्तुवर्धनः सुहांगो लोकसारंगो जगदीशो जनार्दनः भस्मशुद्धिकरो मेरुरोजस्वी शुद्धविग्रहः असाध्या साधुसाध्यश्च भृत्तमर्कटरूपधृको हिरण्यरेता पौराणो रूपजीवहरो बली महाहृदो महागर्ता सिद्धवृन्दारवन्दिता व्याघ्रचर्माम्बरो व्याली महाभूतो महानिधि अमृताशो अमृतवपुः पांचजन्यः प्रवञ्जनः पंचविंशतितत्त्वस्थः पारिजातः परावरः शुल्बः सुव्रतः सूरो ब्रह्मवेदनिधिर्निधिः वर्णाश्रम गुरुर्वर्णी शत्रुजित् शत्रुतापनः आश्रमः क्षपणः क्षामो ज्ञानवान् चलेश्वरः प्रमाणभूतो दुर्गेयः सुपर्णो वायुवाहिनः धनुर्धरो धनुर्वेदो गुणाराशिर्गुणाकरः सत्यः सत्यपरो दीनो धर्मांगो धर्मसाधनः अनन्तदृष्टिनानन्दो दण्डो दमयितादमः अहिवाद्यो महामायो विश्वकर्म विशारदः वीतरागो विनीतात्मा तपस्वी भूतभावनः उन्मत्तवेषः पृच्छन्नो जित्कामो जित्प्रियः कल्याणप्रकृतिः कल्पः सर्वलोकप्रजापतिः तरस्वी तारको धीमान् प्रधानः प्रभुव्यः लोकपालो अन्तरतात्मा कल्पादिः कमलेक्षणः वेदशास्त्र तत्तज्ञो नियमो नियताश्रया
चंद्रः सूर्यः शनिः केतुः वरांगो विद्रुमच्छविः भक्तिवत्सः परब्रह्मो मृगवाणार्पणो अनघः अद्रिद्रियालयः कान्तः परमात्मा जगद्गुरुः सर्वकर्मालयस्तुष्टो मंगल्यौ मंगलावृतः महातपः दीर्घतपः स्तवेष्टः स्थविरो ध्रुवः संवत्सरो व्याप्ति प्रमाणं परमं तपः संवत्सरकरो मंत्रप्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धो महारेता महाबला योगी योग्यो महातेजा सिद्धीश्वरादिरग्रह वसुर्वस्मनः सत्यः सर्वपापहरो हरा सुकीर्ति सोमना श्रीमान वेदांगो वेदविन्मुनिः भ्राजिष्णुर्भोजनं भोक्ता लोकनाथो दुराधरा अमृतः शाश्वतः शांतो बाणहस्तः प्रतापवान् कमण्डलुधरो धन्वी अवाङ्गमनस गोचरः अतीन्द्रियो महामाया सर्वाभासश्चतुष्पथः कालयोगी महानादो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो भूतचारी पुरंदरः निशाचरः प्रेतचारी महाशक्तिर्महादिति अनिर्देश वपुः श्रीमन् सर्वाचारी मनोगति बहुश्रुतो महामायो नियतात्मा ध्रुवो ध्रुवा ओजस्तेजो द्युतिधरो जनकः सर्वशासनः नृत्यप्रियो नृत्यः प्रकाशात्मा प्रकाशकः स्पष्टाक्षरो बुधो मंत्रः समानः सागर संप्लवः युगादिकृद्युगावर्तो गंभीरो वृकवाहिनः इष्टो विशिष्टः सृष्टेष्टः सुलभः सारशोधनः तीर्थरूपस्तीर्थनामा तीर्थदृश्यस्तु तीर्थदः अपां निधिरधिष्ठानं दुर्जयो जयकालवितो प्रतिष्ठितः प्रमाणज्ञो हिरण्यकवचो हरि विमोचनः सुरगणो विद्वेषो बिन्दुसंश्रयः बालरूपोऽवलोन्मत्तो विकर्ता गहनो गुहा करणं कारणं कर्ता सर्वबन्धविमोचनः व्यवसायो व्यवस्थानस्थानदो जगदादिजः गुरुदो ललितो भेदो भवात्मात्मनि संस्थिता वीरेश्वरो वीरभद्रो वीरासन विधिर्विराट वीरचूणामणिर्वेत्ता चिदानन्दो नदीधरा आज्ञाधारत्शूली चासपिविष्टः शिवालयः बालखिल्यो महाचापस्त्यगमांसुर्बधिरा खगा अभिरामः सुशरणः सुब्रह्मण्यः सुधापतिः भगवान् कौशिको गोमान् विरामः सर्वसाधनः ललाटाक्षो विश्वदेहः सारः संसारचक्रभृतो अमोघदण्डो मध्यस्थो हिरण्यो ब्रह्मवर्चसी परमार्था परो मायी शंबरो व्याघ्रलोचनः रुचिर्विरञ्चिः स्वरबन्धुर्वाचस्पतिर्हरपतिः रविर्विरोचनः स्कन्धः शास्तावायुवश्यतो यमः युक्तिरुन्नतकीर्तिश्च सानुरागः परञ्जयः कैलासाधिपतिः कान्तः सविता रविलोचनः विद्वत्तमो वीतभयो विश्वभर्ता निवारितः नित्यो नियतकल्याणः पुण्यश्रवणकीर्तनः दूरस्य वा विश्वसहोधेयो दुःस्वप्ननाशनः उत्तारणो दुष्कृतयः विज्ञेयो दुःस्सहो भवा अनादिर्भूर्भुवो लक्ष्मी किरीटी त्रिदशाधिपः विश्वगोप्ता विश्वकर्ता सुवीरो रुचिरांगदो जननो जन्मादिः प्रीतिमान् नीतिमान्धवो वसिष्ठया कश्यपो भानुर्भीमो भीमपराक्रमः प्रणवः सप्ते पथाचारो महाकोशो महाधना जन्मादिपो महादेवः शकलागम्पारगः तत्त्वं तत्त्वविदेकात्मा विभुर्विश्वविभूषणः ऋषिर्ब्राह्मण ऐश्वर्य जन्म मृत्युजरातिमः पंचयज्ञसमुत्पत्तिर्विश्वेशो विमलोदयः आत्मीयो निरनाद्यन्तो वत्सलो भक्तिलोकधृको गायत्री वल्लभा प्रांशुर्विश्वावासः प्रभाकरः सुरगिरिरतः सम्राट सुखेणासुरशत्रुः अमोघोरिष्टनेमिश्चो कुमुदो विगतज्वरः स्वयं ज्योतिस्तनुर्ज्योति आत्मज्योतिर्चञ्चलः पिङ्गलः कपिलश्मश्रुर्बालनेत्रस्त्रयीतनुः ज्ञानस्कन्धो महानीतिर्विश्वोत्पत्तिरूपप्लवः भगो भवस्वानादित्यो योगपारो दिवस्पतिः कल्याणगुणनामा च पाप्यः पुण्यदर्शनः उदारकीर्तिरुद्योगी सद्योगी सत्सन्मयः
नक्षत्रमालीनाकेशा स्वादिष्ठानपदाश्रयः पवित्रः पापहारी च मणिपूरो न भोगति हृतपुण्डरीकमासीनः शक्रः शान्तो वृकाकपि उष्णो ग्रहपतिः कृष्णः समर्थो अनर्थनाशनः अधर्मशत्रुअज्ञेयः पुरुहूतः पुरस्रुतः ब्रह्मगर्भो बृहद्गर्भो धर्मधेनुर्धनागमः जगदित्यैषी सुगतः कुमारः कुशलागमः हिरण्यवर्णो ज्योतिष्मान्नानाभूतिरतो ध्वनि अरागो नयनादक्षो विश्वामित्रो धनेश्वर ब्रह्मज्योतिर्वसुर्धामा महाज्योतिर्नत्तमः मातामहो मातरिश्वानभस्वानागहार्द्रिको पुलस्त्या पुलिहो अगस्त्यो जातु कर्ण्यः पराशरः निरावरण निर्विरो बैरंचो विष्टरस्रवः आत्मभूरनिरुद्धो त्रिज्ञानमूर्तिर्महायसा लोकवीराग्रणीर्वीरश्चण्डः सत्यपराक्रमः व्यालकल्पो महाकल्पः कल्पवृक्षः कलाधरः अलङ्कारशृणुरचलो रोचिष्णुर्विक्रमोन्नतः आयुः शब्दपतिर्वेगी प्लवनः सिखिसारथि असंसृष्टो अतिथि शक्रपरमाथि पादमापाशनः सुस्रवः विवाह प्रतप्तो विश्वभोजनः जप्यो जगदशमनो जरादिशमनो लोहितात्मा तनूनपात बृहदश्वो नभो योनिः सुप्रतीकस्त्वमिस्त्रः निदागस्तपनो मेघा स्वच्छा परपुरञ्जया सुखानला सुनिष्पन्ना सुरभिः सस्रात्मकः वसन्तो माधवो ग्रीष्मो नभस्यो बीजवाहिनः ओम अंगिरा गुरुरात्रेयो विमलो विश्ववाहिना पावना सुमत्र विद्वांस त्रैविद्यो वरवाहिना मनोबुद्धि अहंकारा क्षेत्रज्ञा क्षेत्रपालकः जमदग्निर्बलाने बलनिधिर्बिगालो विश्वगालवः अघोरो अनुत्तरो यज्ञः श्रेष्ठो निःश्रेयसप्रदः शैलो गगनकुन्दाभो दानवारिन्द्रमः रजनीजनकश्चारुनिशल्यो लोकशल्यधृको चतुर्विधेश्चतुर्भावश्चतुरश्चतुरप्रियः आम्नायोतिशमाम्नायस्तीर्थसेव शिवालयः बहुरूपो महारूपः सर्वरूपश्चराचरः न्यायनिर्मायको न्यायी न्यायगम्यो निरञ्जनः सहस्रमूर्धा देवेन्द्रः सहस्रप्रभञ्जनः मुण्डो विरूपो विक्रान्तो दण्डी दान्तो गुणोत्तमः पिङ्गलाक्षो जनाध्यक्षो नीलग्रीवो निरामयः सहस्रबाहुः सर्वेशः शरण्यः सर्वलोकधृको पद्मासनः परम ज्योतिः पारम्पर्यफलप्रदा पद्मगर्भो महागर्भो विश्वगर्भो विचक्षणः परावरज्ञो वरदो वरेण्यश्च महाश्वनः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामित्रो देवासुरमहेश्वरा देवासुरेश्वरो दिव्यो देवासुरमहाश्रया देवदेवमयो चिन्त्यो देवदेवात्मसम्भवः यद्यो निरसुरव्याघ्रो देवसिंहो दिवाकरः बुधाग्रचरश्रेष्ठः सर्वदेवोत्तमोत्तमः स्यो ज्ञानरतः श्रीमान् सिखिश्रीपर्वतप्रियः वज्रहस्तः सिद्धिखड्गो नरसिंहनिपातनः ब्रह्मचारी लोकचारी धर्मचारी धनाधिपा नंदी नंदीश्वरो अनंतो नग्नवृतधरा शुचि लिंगाध्यक्षासुराध्यक्षो योगाध्यक्षो योगावः सुधर्मा स्वर्गतः स्वर्गस्वरः स्वरमयस्वनः बाणाध्यक्षो बीजकर्ता धर्मकृद्धर्मसंभवा दम्भोलो अर्थविशंभु सर्वभूतमहेश्वरा श्मशानलयस्त्र्यक्षा सेतुरप्रतिमहाकृतिः लोकोत्तरपृष्ठाल्लोकस्त्र्यम्बको नागभूषणः अंधकारी मखद्वेषी विष्णुकन्धरपादनः हीनदोषो अक्षयगुणो दक्षारी पूकदन्तवितो धूजटिः खण्डपरशुः सकलो निष्कलो अनघः कालः सकलाधारा पाण्डुराभो मृडो नटः पूर्णापूरयिता पुण्यः सुकुमारः सुलोचनः सामगे प्रियो क्रूरः पुण्यकीर्तिनामयः मनोजो तीर्थकरो जटिलो जीवितेश्वरः जीवितान्तकरो नित्यो वशुरेता वशुप्रदः सद्गतिः सत्कृतिः सिद्धिः संजातिः खलनकण्टकः कलाधरो महाकालभूतः सत्यपरायणः लोककल्याणकर्ता च लोकोत्तरसुखालयः चंद्र संजीवनः शास्ता लोकगूढ़ो महादीपः लोकबंधुर्लोकनाथा कृतज्ञः कीर्तिभूषणः अनपायोक्षरः कान्तः सर्वशस्त्रभृताम्बरो तेजोमयो द्युतिधरो
लोकानामग्रणी रणु शुचिस्मितः प्रसन्नात्मा दुर्जेयो दुरतिक्रमः ज्योतिर्मयो जगन्नाथो निराकारो जलेश्वरः तुम्बवीणो महाकोपो विशोकः शोकनाशनः त्रिलोकपस्त्रिलोकेशः सर्वशुद्धिरधोक्षजः अव्यक्तिलक्षणो देवो व्यक्ताव्यक्तो विशाम्पतिः वरशीलो वरगुणः सारो मानधनो भयमयः ब्रह्मा विष्णु प्रजापालो हंसो हंसगतिर्भयः वेदा विधाता माधाता च सृष्टा हर्ता चतुर्मुखा कैलासशिखरावासी सर्वावासी सदागति हिरण्यगर्भो द्रुहिणो भूतपालोत भूपति सद्योगो योग विद्योगी वरदो ब्राह्मण प्रियः देवप्रियो देवनाथो देवज्ञो देवचिन्तकः विषमाक्षो विशालाक्षो वृखदो वृखवर्धनः निर्ममो निरहंकारो निर्मोहो निरुपद्रुवः दर्पया दर्पदो दृप्ता सर्वर्तुर्परिवर्तकः सहस्रजित सहस्रार्ची स्निग्ध प्रकृति दक्षिणा भूत भवन्नाथा प्रभो भूतिनाशनः अर्थो अनर्थो महाकोशः परकारैक पंडितो निष्कंटकः कृतानंदो निर्व्याजो व्याजमर्दनः सत्ववान् सात्विकः सत्यकीर्तिः स्नेह कृतागमः अकंपितो गुणग्राही नैकात्मा नैककर्मकृतो सुप्रीता सुमुखा सूक्षा सुकरो दक्षिणानिलः नन्दीस्कन्धधरो धुर्यः प्रकटः प्रीतिवर्धनः अपराजिता सर्वसत्त्वो गोविन्दः सत्त्ववाहिना अधृता स्वधृता सिद्धा पूतिमूर्तिर्यशोधना बाराह शृंग धृक्संगी बलवान एक नायका श्रुति प्रकाशः श्रुतिमान एक बंधुने कृतो श्रीवत्सल स्वारंभा शांत भद्रा समो यशः भूषयो भूषणो भूतिर्भूतकृत भूत भावना अकंपो भक्तिकायस्तु कालः नीललोहितः सत्यव्रत महात्यागी नित्य शांति परायणः प्रार्थवृत्तिर्वरदो विरक्तस्तु विशारदः शुभदा शुभकर्ता च शुभनामा शुभाशुयम् अनर्थितो अगुणः साक्षी अकर्ता कनकप्रभा स्वभावभद्रो मध्यस्था शत्रुघ्नो विघ्ननाशनः शिखंडी कपची शूली जटी मुंडी च कुंडली अमृत्युः सर्वदिक्सिंहस्तेजो राशिर्महामणि असंख्ययो प्रमेयात्मा वीरवान् वीरकोविदः वेद्यश्चो वियोगात्मा परावरमुनीश्वरः अनुत्तमो दुराधर्षो मधुरप्रियदर्शनः सुरेशः शरणं सर्वः शब्द ब्रह्मसुतां गतिः कालपक्षा कालकालः कङ्कणी कृतवासुकी महेश्वासो महीभर्ता निष्कलङ्को विशृङ्खलः द्युमणेस्तरणर्धन्या शुद्धिदा शुद्धिसाधनः विश्रुता संवृता स्तुत्यो बीढो रसको महाबला सवयोनिरातंको नर नारायण प्रिया निर्लेपो निष्प्रपंचात्मा निर्व्यंगो व्यंगनाशनः स्तव्यः स्तवप्रियः स्तोताभ्यासमूर्ति निरंकुशः निर्वद्यमयोपायो विद्याराशिरसप्रियः प्रशांति बुद्धि अक्षुण्णः संग्रही नित्यसुंदरः वैयाग्रधुर्यो धात्रीशा शाकल्यः सर्वरीपतिः परमार्थि गुरुर्दत्तः सूरिराश्रितवत्सलः सोमो रसज्ञो रसदाः सर्वसत्त्वबलबलम्बनः एवं नाम्नां सहस्रेण तुष्टाो हि हरं हरि प्रार्थयामास शम्भुं वै पूजयामास पंकजै तथा सा कौतिकी शम्भुश्चकारि चरितं द्विजा महाद्भुतं सुखकरं तदेव शृणुतादरात् श्रीमद्शिवमहापुराणे चतुर्थ्यां कोटिरुद्रसंहितायां सहस्रनाम वर्णनं नाम ओं नमः देहि सौभाग्यारोग्यं देहि मे परम